दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे। अस्मिन् दिने वयं महाकविश्लोकेन आरम्भं कुर्मः। अस्मिन् दिने त्रयः विषयाः अस्माभिः चिन्त्यन्ते। प्रथमविषयः गौणीवृत्तिः, द्वितीयः विषयः व्यञ्जनावृत्तिः, तृतीयः विषयः तात्पर्यम् इति वृत्तिः अस्ति वा न वा इति। अत्र प्रथमतः गौणीं वृत्तिं पश्यामः। पदस्य पदार्थस्य च मुख्यः सम्बन्धः शक्तिः भवति। अमुख्यः सम्बन्धः लक्षणा भवति। नैयायिकाः शक्तिं लक्षणाञ्च पदपदार्थ सम्बन्धत्वेन स्वीकुर्वन्ति। एतदपेक्षया अधिकतया गौणी वृत्तिः तैः न स्वीकृता। कुत्र गौणी वृत्तिः भवति इति पश्यामः। सिंहो माणवकः इति प्रयोगः वर्तते। सिंह सादृश्यं माणवके बोध्यते। किं नाम सादृश्यं? सिंहे यः गुणः शूरत्वादिः गुणः तत्सदृशः शूरत्वादिः गुणः माणवके अस्मिन् वर्तते इति कृत्वा सिंहो माणवकः इति प्रयुज्यते। तत्र नैयायिकाः वदन्ति सिंहपदस्य सिंहगत गुणसदृश गुणवती लक्षणा एवञ्च लक्षणैव भवतु, अतिरिक्ता वृत्तिः मास्तु इति वदन्ति। गौणीं वृत्तिम् अधिकतया मीमांसकाः स्वीकुर्वन्ति। तत्सिद्धि जाति सारूप्य प्रशंसा भूमलिंग समवायाः इति एकं सूत्रं वर्तते, जैमिनीयं सूत्रम्। तत्र एतैः निमित्तैः गौणी वृत्तिः भवति इति उपपादितं वर्तते। आचार्यः कुमारिलभट्टः लक्ष्यमाण गुणैर्योगात् वृत्तेः इष्टा तु गौणता इत्युक्तवान्। सिंहो माणवकः इति उदाहरणं तत्र सिंहवृत्ति गुण सदृश गुणवत्वेन माणवकः बोध्यते। तत्र लक्षणा भवितुम् अर्हति वा इति प्रश्नः। तत्र मीमांसकाः वदन्ति अत्र लक्षणा न भवति। लक्षणा नाम शक्यसम्बन्धः। अत्र सिंहसम्बन्धः माणवके न विवक्षितः, अपितु सिंहवृत्ति गुण सदृश गुणवान् इत्येव
अर्थः विवक्षितः। सः गुणः कः? क्रूरत्वरूपगुणः, प्रसह्यकारित्वरूपगुणः, शूरत्वरूपगुणः, यः कोऽपि वा गुणः भवतु। तर्हि सिंहो माणवकः इति प्रयुक्ते शाब्दबोधः एवं भवति शूरो माणवकः इति। यदि सिंह सदृशः माणवकः इति बोधः भवेत् तदा तत्र लक्षणा वक्तुं शक्यते। इति मीमांसकानाम् अभिप्रायः। तत्र अन्यदपि उदाहरणं तैः उच्यते। खपुष्पं भवत् सिद्धान्तः इति वाक्यं। भवतः सिद्धान्तः खपुष्प सदृशः भवति इति तत्र विवक्षितम्। खं नाम आकाशः। आकाशपुष्पं यथा अप्रसिद्धम् असत् तथा भवदीय सिद्धान्तोऽपि तुच्छः इति कथने तात्पर्यम्। तत्र खपुष्पे यो गुणः वर्तते तत्सदृशः गुणः सिद्धान्ते वर्तते इति वक्तुं न शक्यते। खपुष्पम् इत्येव वस्तु असत्। अतः ते वदन्ति खपुष्पे वर्तमानम् असत्वं सिद्धान्ते आरोप्यते। अलङ्कारेषु अपि सौन्दर्यस्य तरङ्गिणी तरणिमोत्कर्षस्य हर्षोद्गमः इत्यत्र सौन्दर्यस्य तरङ्गिणी इति उक्तमस्ति, प्रयुक्तं वर्तते। तदपि स्वीकर्तुं शक्यते। आहत्य मीमांसकमते गौणी इति अतिरिक्ता वृत्तिः स्वीकृता। सा वृत्तिः गुणेन निमित्तेन भवति। सिंहः माणवकः इत्युक्तौ सिंहपदस्य शक्यार्थः सिंह, लक्ष्यार्थः सिंहगतः गुणः, शूरत्वरूपगुणः इति स्वीक्रियताम्। तेन गुणेन तत्सदृश गुणवतः बोधनं भवति इति प्राचीन मीमांसकाः। नवीन मीमांसकास्तु लक्षण अनन्तरं गौणी इति वृत्तिद्वयं मास्तु। सिंह शब्दः स्ववाच्य सिंहगत, सिंहगतो नाम सिंह वृत्ति इत्यर्थः। स्ववाच्य सिंहवृत्ति शूरत्व सदृश शूरत्ववन्तं बोधयति गौण्या वृत्त्या इति वदन्ति। गौणी वृत्ति विषये महान् विचारः प्रथमाध्यायस्य चतुर्थपादे कृतः वर्तते भाष्यादिषु। तत्र मया पूर्वे उक्तं किल, बहूनि गौणी वृत्तेः निमित्तानि तत्र प्रदर्शितानि वेदे उपयुक्तानि। इयं गौणी वृत्तिः मास्तु लक्षणैव भवतु इति वदतां नैयायिकानां कः अभिप्रायः?
शक्य संबंधो लक्षण सच शक्य संबंध क्वचित साक्षात् गंगायां घोषः इत्यत्र सामीप्यं संबंधः। शक्यं नाम वाच्यं, शक्य संबंधः गंगायां घोषः इत्यत्र घोषे साक्षात् संबंधः। सिंहो माणवकः, अग्निर्माणवकः, आदित्यः यूपः, यजमानः प्रस्तरः इत्यादिषु परंपरा संबंधः। एवञ्च शक्य संबंधः साक्षात् संबंधः एव भवति इति कोऽपि निर्बन्धः नास्ति। अतः गौणी वृत्तिः पृथक् न स्वीकर्तव्या इति नैयायिकानाम् आशयः। परन्तु आलङ्कारिकाः अपि गौणी वृत्तिं स्वीकुर्वन्ति। तेषां मतेपि गौणी वृत्तिः वर्तते। गौणी वृत्तेः बहूनि उदाहरणानि प्रतापरुद्रीये अन्यत्र ग्रन्थेषु प्रदर्शितानि वर्तन्ते। वेदान्तिनः, अद्वैत वेदान्तिनः भाट्टमत अनुसारिणः गौणीं वृत्तिं स्वीकुर्वन्ति। विशिष्टाद्वैत वेदान्तिनः गौणी वृत्ति विषये कुत्रचित् स्वीकारं प्रदर्शयन्ति, कुत्रचित् उदासीनाः भवन्ति। उभयथापि वाक्यानि वर्तन्ते। एवञ्च गौणी वृत्तिः स्वीकर्तव्या वा न वा इति विचारे सत्यपि तादृश प्रयोगाणाम् उपादनं सर्वैरपि दार्शनिकैः कर्तव्यम् इति सम्मतं वर्तते। अनन्तरं व्यञ्जनावृत्तिः। व्यञ्जनावृत्ति विषये तत्र विचारः वर्तते। नैयायिकाः व्यञ्जनावृत्तिं न स्वीकुर्वन्ति। तेषाम् अयम् आशयः शक्तिः लक्षणा इति वृत्तिद्वयमेव स्वीकर्तव्यम्। व्यञ्जना इति वृत्तिः नापेक्षिता इति। आलंकारिकास्तु शब्दशक्तिमूला अर्थशक्तिमूला इति व्यञ्जनाद्वयं प्रतिपादयन्ति। उदाहरणं किं? दूरस्थाः भूधराः रम्याः इति। पर्वताः भूधराः दूरे वर्तमानाः रम्याः भवन्ति। समीपे वयं गच्छामश्चेत् तत्र वृक्षाः भवेयुः, कण्टक युतानि तत्र मार्गचिह्नानि भवेयुः, बहु क्लेशः भवेत्। दूरस्थाः भूधराः रम्याः इति। भूधर शब्दस्य राजा इत्यपि अर्थः वर्तते। राजानः दूरस्थाः रम्याः इत्यपि अर्थः। एक एव शब्दः भूधर शब्दः। अयं शब्दः एक एव भूधर शब्दः अर्थद्वयं प्रतिपादयति। प्रथमतः पर्वतरूप अर्थं प्रतिपादयति, अनन्तरं राजरूप अर्थं प्रतिपादयति। कथम् इति चेत् व्यञ्जनावृत्त्या।
अत्र व्यञ्जनावृत्तिः आलङ्कारिकाणाम् अत्यन्तम् अभीष्टा वृत्तिः। व्यञ्जना नास्ति चेत् चमत्कारः एव न भवति। अतः अत्र शब्दशक्तिमूल शब्दस्य भूधर शब्दस्य या शक्तिः उभयत्र शक्तिः तच्छक्तिमूला व्यञ्जनावृत्तिः भवति इति ते वदन्ति। अनन्तरम् अर्थशक्तिमूला व्यञ्जनावृत्तिः भवति। तत्र उदाहरणं गच्छ गच्छसि चेत् कान्त पन्थानः सन्तु ते शिवाः ममापि जन्म तत्रैव भूयात् यत्र गतो भवान् इति। तत्र काचन प्रिया पति विरहम् असहमान एवं ब्रवीति, गच्छ गच्छसि चेत् कान्त तव पन्थानः मंगलमयाः भवन्तु भवान् यत्र गच्छति तत्र ममापि जन्म भवतु इति वदति। तत्र प्रतीयमानः अर्थः साधारणः। अन्यत्र यत्र पतिः गच्छति तत्र स्वस्याः जननम् इच्छति इति। परन्तु व्यञ्जनावृत्त्या पति गमनोत्तरम् अस्याः मरणं निरूप्यते। इयम् अर्थशक्तिमूला व्यञ्जना इति वदन्ति। अत्र एकः विषयः वक्तव्यः अलङ्कारिकमते। पदं हि एकम् अर्थं बोधयति, अनन्तरम् अन्यम् अर्थं कथं बोधयेत्? विरम्य व्यापारयोगः इति कश्चन न्यायः वर्तते। विरम्य व्यापारयोगः इत्यस्य अर्थः शब्दः एकं कार्यं करोति चेत् पुनः कार्यान्तरं न करोति। तथा सति शब्दस्य कार्यगौरवं भविष्यति इति प्रश्नः। दूरस्थाः भूधराः रम्याः इति वाक्यं प्रथमम् एकम् अर्थं प्रतिपाद्य पुनः अर्थान्तरं प्रतिपादयति इत्युक्तौ। शब्दस्य कार्यद्वयं जातम् इति गौरवम्। इदं गौरवं समाधीयते आलङ्कारिकैः। को दोषः? शब्दस्य अयं महिमा, अयं व्यापारः उपरिष्टादपि गत्वा कञ्चन नूतन विषयं प्रतिपादयितुं शक्नोति। सोऽयं ईषुवत् दीर्घतरो व्यापारः इति ते वदन्ति। ईषुः बाणः, बाणः तत्र प्रक्षिप्यते चेत् प्रथमतः शरीरस्य उपरि भागं विध्यति, अनन्तरम् अन्तः वर्तमानभागं विध्यति, तदनन्तरं तदन्तः वर्तमानं भागं विध्यति।
यथा भगवता रामचंद्रेण सालवृक्षाः भिन्नाः एकेन बाणेन तद् मनसि धर्तव्यम्। सोऽयं इषुवत् दीर्घतरो व्यापारः इति ते वदन्ति। अतः व्यञ्जनावृत्तिः स्वीकर्तव्या इति तेषाम् अभिप्रायः। नैयायिकास्तु वदन्ति तत्र शब्दशक्तिमूला व्यञ्जना नापेक्षिता, शब्दशक्त्यैव अर्थद्वयं प्रतीयते। दूरस्थाः भूधराः रम्याः इति प्रथमतः प्रयुक्तम्। दूरे वर्तमानाः पर्वताः रम्याः इति अर्थः प्रतीयते। इदं वाक्यं पुनः मनसा सः आवर्तयति चेत् तदानीम् एवं गृह्णाति, दूरस्थाः राजानः रम्याः, समीपे न गन्तव्यम्। कालिदासेन महाकविना उक्तमस्ति, न च न परिचितः न चाप्यरम्यः चकितमुपैमि तथापि पार्श्वमस्य इति मालविकाग्निमित्रे गणदासस्य वाक्यमिदम्। तत्र अर्थद्वयमपि प्रतीयते। प्रथमवाक्येन एकः अर्थः प्रतीयते, आवृत्तिकरणेन द्वितीयवाक्यार्थः आगच्छति। व्यञ्जनायाः का आवश्यकता? तात्पर्यम् अस्ति चेत् उभयमपि ज्ञायते। गच्छसि चेत् कान्त इत्यत्र अर्थशक्तिमूला व्यञ्जना। तत्र शब्दस्य अर्थद्वयं तु नास्ति इति चेत् तत्र वदति नैयायिकः, अनुमानं क्रियते, इयं मद्गमनोत्तरं प्राणवियोगं करिष्यति। विलक्षणशब्दप्रयोगं करोति किल इति अनुमानं तत्र क्रियते। अतः प्राणवियोगः तत्र अनुमीयते इति तत्र वदति। मद्गमनोत्तरं प्राणवियोगं करिष्यति विलक्षणशब्दप्रयोक्तृत्वात् इति अनुमानप्रमाणेनैव सः अर्थः लभ्यते चेत् किमर्थं व्यञ्जनावृत्तिः स्वीकर्तव्या इति नैयायिकानाम् अभिप्रायः। परन्तु आलङ्कारिकाः रसिकाः ते वदन्ति, इयं व्यञ्जनावृत्तिः रसिकानां प्रसिद्धा वर्तते। आलङ्कारिकाणां रसिकाः इति नाम, सहृदयाः इति नाम। सहृदय हृदय आस्वाद हेतुः इयं व्यञ्जना वृत्तिः भवति। अद्वैत सिद्धि ग्रन्थे मधुसूदन सरस्वत्यः व्यञ्जनावृत्तिः स्वीकर्तव्या इति विलिख्य तदनन्तरं व्यक्तिविवेकः इति कश्चन आलङ्कारिकग्रन्थः, तद्ग्रन्थे व्यञ्जनावृत्तिः न स्वीकर्तव्या। व्यञ्जनावृत्तिः यत्र स्वीक्रियते तत्र अर्थापत्तिप्रमाणमेव भवति इति तद्रीत्या उपपादनं कृत्वा व्यञ्जनावृत्तिः मास्तु इति उपपादनं कृत्वा अनन्तरं व्यञ्जनावृत्तिः स्वीकर्तव्या इति निर्णयम्। अतः वेदान्तिनापि व्यञ्जनावृत्तौ तात्पर्यम् अस्ति। व्यक्तिविवेकः इति महान् ग्रन्थः
तत्र व्यञ्जनावृत्तेः खण्डनं कृतम्। अर्थापत्तिः इति एकं प्रमाणम्। अर्थापत्तिः भवद्भिः ज्ञाता स्यात्। देवदत्तः अरोगः, देवदत्तः अरोगः, दिवा न भुङ्क्ते परन्तु पीनः वर्तते। तेन किम् अस्माभिः ज्ञायते? रात्रौ भुङ्क्ते इति ज्ञायते, अर्थात् ज्ञायते। दिवा न भुङ्क्ते परन्तु पीनः वर्तते। दिवा अभुञ्जानस्य पीनत्वं तावत् रात्रिभोजनं विना अनुपपन्नम् इति रात्रिभोजनं कल्प्यते। तद्वत् व्यञ्जनावृत्तिः न स्वीकर्तव्या। यद्यत् नूतनं वस्तु लभ्यते तत् अर्थापत्या लभ्यते इति व्यक्तिविवेके उक्तं। तत् मधुसूदन सरस्वतीभिः अपि न स्वीकृतम्। तत्र व्यञ्जनावृत्तिः स्वीकर्तव्या इत्यत्र अन्यदपि प्रमाणम् अस्ति। वयं काव्यं पठामः। काव्यपठनेन कश्चन चमत्कारः अपेक्षितः। रामः ग्रामं गच्छति, अत्र कः चमत्कारः वर्तते? तच्छ्रवणेन कोऽपि चमत्कारः न भवति। रामः ग्रामं गच्छति, परन्तु कश्चन चमत्कारः अपेक्षितः। चमत्कारः अपेक्षितः। लौकिक उदाहरणम् एकं वदामि। पत्रिकायां विषयः दीयते किल? पत्रिकायां विषयः दीयते। कश्चन श्वा मनुष्यं दशति स्म। पत्रिकायां तु न स्थाप्यते। मनुष्यः श्वानं यदि दशति तदानीं पत्रिकायां विषयः भवति। तत्र चमत्कारः भवति। तद्वत् प्रतीयमानं पुनरन्यदेव वस्त्वस्ति वाणीषु महाकवीनां। तत्र वदति प्रतीयमानं पुनः अन्यदेव वस्त्वस्ति वाणीषु महाकवीनां। महाकवयः वदन्ति, तत्र अन्यत् किञ्चित् स्फुरति। तद् व्यञ्जनावृत्त्या स्फुरति। व्यञ्जनावृत्त्या स्फुरति। व्यञ्जनावृत्तेः इदमेव महत्त्वम्। तत्र एकम् उदाहरणम् उक्तं। यत्तत् प्रसिद्धावयवातिरिक्तं विभाति लावण्यमिवाङ्गनासु इति। तत्र या स्त्री सुन्दरी वर्तते, न एकैक अवयवेषु सौन्दर्यं वर्तते। एकैक अवयवेषु सौन्दर्यं वर्तते, परन्तु समूहे एकं लावण्यं वर्तते। तत् अवयवापेक्षया अतिरिक्तम् अवयवेषु यत् सौन्दर्यम् अस्ति तदपेक्षया अतिरिक्तं भवति। तत् लावण्यम् इति। तत्र आलङ्कारिकाः वदन्ति, इदमेव लावण्यम् अत्र व्यञ्जनावृत्त्या बोध्यते काव्येषु। तत्र लोकोत्तरः कश्चन आह्लादः काव्यपठनेन भवति। अयम् आह्लादः व्यञ्जनावृत्त्या भवति इति तेषाम् अभिप्रायः। प्रसिद्धः श्लोकः वर्तते।
निःशेषच्युतसन्दनं स्तनतटं निर्मृष्टरागोधरः इति कश्चन प्रसिद्धः श्लोकः वर्तते। वापीं स्नातुम् इतो गतासि न पुनस्तस्यागमस्य अन्तिकम् इति अस्ति। त्वं तस्य अधमस्य पुरुषस्य अन्तिकं न गता इति वदति। अयम् अर्थः साक्षात् प्रतीयते, परन्तु अन्यद् वस्तु प्रतीयते। त्वं तस्य सविधे गतवती एव इति। एतादृश चमत्कारः व्यञ्जनावृत्तिं विना उपपादयितुं न शक्यते इति आलङ्कारिकाः वदन्ति। तत्र अन्यदपि व्यञ्जनावृत्तेः स्वीकारे हेतुः भवितुमर्हति, निदानं भवितुमर्हति। किं तत् इति चेत् वयं गतं सम्प्रति शोचनीयतां समागम प्रार्थनया कपालिनः इत्यस्ति। अत्र जुगुप्सा प्रतीयते। इयं जुगुप्सा कपालिनः इति पदेन प्रतीयते वा, पिनाकि पदबलेन प्रतीयते वा इति चेत् तत्र व्यञ्जना अपेक्षिता, व्यवस्था भवति। इयं व्यवस्था व्यञ्जनया भवति। एवञ्च अस्माभिः पूर्वोक्तं मया स्मार्यते। सोऽयं इषुवत् दीर्घ दीर्घतरो व्यापारः। एकवारम् एकः अर्थः प्रतिपाद्यते चेत् द्वितीयः अर्थः न प्रतिपादनीयः इति नास्ति इति रसिकाः आलङ्कारिकाः वदन्ति। नैयायिकास्तु न सहन्ते, ते व्यञ्जना इति पृथक् वृत्तिः मास्तु, शक्ति मर्यादया एव ज्ञायते सः अर्थः, अथवा अनुमानेन लभ्यते इति वदन्ति। परन्तु नैयायिकाः अपि एवं ब्रुवन्ति। अनुभवः प्रमाणं सर्वत्र। अनुभवेनैव कश्चन पदार्थः अस्ति नास्ति इति वयं ब्रूमः। घटः अस्ति इति वयं ब्रूमः अनुभवबलात्। अत्र घटो नास्ति इति वयं ब्रूमः अनुभवबलात्। अनुभवबलात् एवञ्च अनुभवः अस्माकं शरणं भवति। अनुभवः अस्माकं शरणीकरणीयः भवति। शक्तिः लक्षण इति वृत्तिद्वयम् अस्ति इति कथं वयं जानीमः? अयं पदार्थः घटः घटशब्द अभिधेयः। घटः घटशब्दाभिधेयः इति एकं प्रयोगम् आश्रित्य घटशब्दस्य घटरूप अर्थे अभिधा वर्तते इति वयं ब्रूमः। अभिधा नाम शक्तिः। मीमांसकमते शक्तिः अन्या, अभिधा अन्या। आलङ्कारिकमतेपि शक्त्यपेक्षया अभिधा अन्या। अत्र अस्माकं सा समस्या मास्तु, शक्तिः एव अभिधा इति स्वीकुर्मः। घटः घटशब्दस्य अभिधेयः इति प्रयोगः वर्तते। अनेन प्रयोगेण
शक्तिः इति कश्चन सम्बन्धः अस्ति इति ज्ञायते। मञ्चाः क्रोशन्ति इत्यत्र मञ्च शब्दः मञ्चस्थपुरुषे लाक्षणिकः इति व्यवहारः वर्तते। अनुभवबलात् लक्षणामपि स्वीकुर्मः। तथा अनेन शब्देन अयम् अर्थः व्यङ्ग्यः इति अनुभवः सर्वेषाम् अस्ति। एवम् अनुभवः सर्वेषाम् अस्ति चेत् गीर्वाणगुरुणा बृहस्पतिनापि व्यञ्जनावृत्तिः निराकर्तुं न शक्यते इति नैयायिकाः वदन्ति। एवञ्च अनुभवबलात् व्यञ्जनावृत्तिः यदि सिद्ध्यति तदा व्यञ्जनावृत्तिः केनापि निरसितुं न शक्यते इति नैयायिकाः अन्ते लिखन्ति। परन्तु परमसिद्धान्ते नैयायिकाः व्यञ्जनावृत्तिं न स्वीकुर्वन्ति इति अन्यदेतत्। रसिकानां मतं यदि स्वीकुर्मः व्यञ्जनावृत्तिः स्वीकर्तव्या एव। इतः परं वयं तात्पर्यवृत्तिं पश्यामः। प्रथमतः इदं द्रष्टव्यं तात्पर्यं नाम किम्। तत्प्रतीति इच्छया उच्चरितत्वं तात्पर्यम्। पश्यन्तु, सैन्धवम् आनय इति कश्चित् प्रयुङ्क्ते। सैन्धव शब्देन लवणम् उच्यते। सिन्धु देशे जातः अश्वः उच्यते। सैन्धवम् आनय इति प्रयुङ्क्ते। तत्र लवणम् आनेतव्यम् इत्यर्थो वा अश्वः आनेतव्यः इत्यर्थो वा इति चेत् तत्र तात्पर्यं नियामकम्। लवणप्रतीति इच्छया सैन्धवपदम् उच्चरितं चेत् तत्र लवणस्य बोधः। अश्वप्रतीति इच्छया उच्चरितं चेत् तत्र अश्वस्य बोधः। इयं व्यवस्था सर्वैरपि ज्ञायते। मया ह्यः अपि उक्तं हरिः पूज्यः इत्युक्तौ। किं सूर्यः पूज्यो वा विष्णुः पूज्यो वा इति संशयः भवति। एतादृशस्थले वक्तुः तात्पर्यं नियामकं भवति। मया तात्पर्यज्ञानं शब्दबोधं प्रति कारणम् इति विषये अग्रे वक्ष्यते। इदानीं किं मया उच्यते इति चेत् तात्पर्यम् इति अतिरिक्ता वृत्तिः अस्ति वा न वा इति विचारः क्रियते। मम्मटाचार्यः स्याद् वाचनिकः लाक्षणिकः शब्दोत्र व्यञ्जकः त्रिधा वाच्यादयः तदर्थाः स्युः तात्पर्यार्थोऽपि केषुचित् इति उक्तवान् मम्मटाचार्यः काव्यप्रकाशकारः। वाचनिकः अर्थः लाक्षणिकः अर्थः व्यञ्जकः शब्दोऽपि वर्तते। पुनः वदामि, वाचनिकः शब्दः नाम शक्त्या बोधकः शब्दः,
लक्षणया बोधक शब्दः व्यंजक शब्दः च वर्तते। वाचनिक शब्देन वाच्यः अर्थः बोध्यते, लाक्षणिक शब्देन लक्ष्यः अर्थः बोध्यते, व्यंजक शब्देन व्यंग्यः अर्थः बोध्यते इति उक्त्वा सः आचार्यः तात्पर्यार्थोऽपि केषुचित् इति उक्तवान्। वयं प्रथमतः नैयायिक सिद्धान्तं पश्यामः, अनन्तरं तद्विषये ग्रन्थान्तरे कथम् अस्ति इति ब्रूमः। नैयायिकाः एवं वदन्ति, पदात् अर्थस्य उपस्थितिर्भवति, उपस्थितिर्नाम स्मरणं, तदनन्तरं तात्पर्यज्ञानेन शाब्दबोधः भवति इति सैन्धवम् आनय इत्युक्तं। पदानि श्रुतानि अर्थबोधो जातः, पदानि श्रुतानि अर्थबोधः अर्थस्मरणं जातम्, अनन्तरं तात्पर्यज्ञानं भवति। वक्तुः कस्मिन् अर्थे तात्पर्यम् इति अयं जानीते, अवगच्छति। अवगत्य अयं पुरुषः किं करोति, लवण आनयनं कर्तव्यम् इति वाक्यार्थबोधं प्रतिपद्यते, अथवा अश्वकर्मक आनयनं कर्तव्यम् इति वाक्यार्थबोधं प्रतिपद्यते। परन्तु तत्र कारणं किं? तात्पर्यज्ञानम्। इदञ्च तात्पर्यज्ञानं पदात् अर्थोपस्थितौ सत्याम् अनन्तरं कार्यं करोति। शक्तिः, लक्षण, गौणी, व्यंजन एतादृश वृत्तयः, वृत्तयः नाम पदस्य व्यापारः, एतादृश वृत्तयः पदार्थस्मरणं कुर्वन्ति। पदार्थस्मरणं प्रति हेतुभूताः अन्याः वृत्तयः, पदार्थस्मरणं प्रति हेतुभूताः अन्याः वृत्तयः। तात्पर्यं वृत्तिः चेत् तात्पर्यवृत्त्या पदार्थस्मरणं न भवति। पदार्थे स्मृते सति तात्पर्यं तत्र उपयुज्यते। सैन्धवशब्देन अर्थद्वयमपि स्मृतं, तदानीं तात्पर्यज्ञानं नियमयति। लवणः बोधनीयः, लवणं बोधनीयं, तत्र अश्वः बोधनीयः इति नियमयति इति व्यवस्था भवति। एवञ्च तात्पर्यार्थः नाम तात्पर्यवृत्त्या कश्चन अर्थः बोध्यते इति मम्मटाचार्यस्य अभिप्रायः इति न युक्तम्। मम्मटाचार्यः तस्मिन् अर्थे इदं नोक्तवान्, पुनः वदामि, तात्पर्यं नाम पृथक् वृत्तिः नास्ति। तत्र काव्यप्रकाश वाक्यस्य अर्थं वयं ब्रूमः। तात्पर्यार्थोऽपि केषुचित् इत्यस्य अर्थः तात्पर्यविषयीभूतः वाक्यार्थः बोध्यते इत्यर्थः। पदानि बहूनि प्रयुज्यन्ते, एकैकस्य पदस्य अर्थः भवति, अर्थस्य स्मरणं भवति, परन्तु यः अर्थः निष्कृष्टः आगच्छति सः अर्थः
तात्पर्य विषयीभूतः अर्थः। वक्तुः यत् तात्पर्यमस्ति तत् तात्पर्य आनुगुण्येनैव अस्माभिः अर्थग्रहणं कर्तव्यं। वक्ता मंचाः क्रोशन्ति इति वदति, अस्माभिः मंचाः क्रोशन्ति इति अर्थग्रहणं न कर्तव्यं किल। मंचस्थाः पुरुषाः क्रोशन्ति इति किल अर्थग्रहणं कर्तव्यं। वक्तुः तात्पर्यं ज्ञात्वा अर्थग्रहणं कर्तव्यम् इत्येव मम्मटाचार्यस्य अभिप्रायः। जयन्तभट्टः आचार्यः पदानां द्वयी शक्तिः अभिधात्री तात्पर्य शक्तिश्च इति ब्रूते। पदानां द्वयी शक्तिः अभिधात्री, अभिधात्री नाम शक्तिः, अन्या शक्तिः लक्षणा व्यंजना या कापि भवतु तात्पर्य शक्तिः इति शब्देन सह ब्रूते। तत्र मीमांसकाः व्याकरणाधिकरणे इमं विषयं विचारयन्ति। व्याकरणाधिकरणम् इति एकम् अधिकरणं वर्तते प्रथमाध्यायस्य तृतीयपादे मीमांसा शास्त्रे। तत्र तात्पर्य वृत्तिः स्वीकर्तव्या इति पूर्वपक्षं विधाय आचार्यः खण्डदेवः तात्पर्य शक्तिः न तात्पर्य वृत्तिः न स्वीकर्तव्या इति उक्तवान्। परन्तु प्राचीनाः मीमांसकाः पार्थसारथि मिश्राः न्यायरत्नाकरे तात्पर्याख्यां वृत्तिं लिखितवन्तः। पार्थसारथि मिश्राः वार्तिकस्य व्याख्यातारः। ते तात्पर्याख्यां वृत्तिं स्वग्रन्थे लिखितवन्तः। वार्तिकस्य, तंत्रवार्तिकस्य प्रसिद्धं व्याख्यानं वर्तते न्यायसुधा इति। तस्य राणकम् इति अपरं नाम। अत्यन्तं विस्तृतं व्याख्यानं, भट्ट सोमेश्वरेण कृतं व्याख्यानं। तत्र कृदन्त शब्दस्थले अवाच्यत्वेपि भावनायाः तात्पर्यवृत्त्या शाब्दत्वम् इति उक्तम्। भावना भावना आख्यात प्रत्ययस्य अर्थः। ति इत्यस्य, ते इत्यस्य वा अर्थः। आख्यात प्रत्ययस्य भावना अर्थः। भावना अर्थः भवति आख्यात प्रत्ययस्य कृदन्तस्थे का गतिः इति पृष्टं। पाचकः लावकः इति कृदन्तस्थलं। तत्र भावना वाच्या नास्ति, तात्पर्यवृत्त्या भावना बोध्यते इति कृत्वा भावनायाः शाब्दत्वम् इति उक्तमस्ति न्यायसुधाकारेण। इदानीं प्रश्नः, तात्पर्यं वृत्तिः इति प्राचीनाः मीमांसकाः वदन्ति, नवीनाः मीमांसकाः नाङ्गीकुर्वन्ति। मम्मटाचार्यवाक्यस्य व्याख्यानम् अस्माभिः कृतं। जयन्तभट्टैः तात्पर्यशक्तिः इति प्रयोगः कृतः। तार्किकास्तु तात्पर्यवृत्तिं नाङ्गीकुर्वन्ति। तत्त्वचिन्तामणिकाराः नवीनन्यायस्य प्रधान आचार्याः गङ्गेशोपाध्यायाः तात्पर्यवृत्तिं न स्वीकुर्वन्ति। तेषामिदं वाक्यं बहुशः
तत्र नवीनग्रन्थेषु उदाहृतं वाक्यं तात्पर्याधीना हि वृत्तिः न वृत्त्यधीनं तात्पर्यम् इति। तत्र तात्पर्यस्य वृत्तित्वं ते न स्वीकुर्वन्ति। तर्हि इदानीं प्रश्नः तिष्ठति, तात्पर्यं वृत्तिर्वा न वा इति। अत्र एवं समाधानम् अस्माभिः चिन्तयितुं शक्यते। अयं सूक्ष्मः विषयः, तात्पर्यं न वृत्तिः। ये तावत् तात्पर्यात् बोधः भवति इति वदन्ति, ते तात्पर्येण बोधः भवति इति ये वदन्ति, ते तावत् तात्पर्येण वाक्यार्थबोधः भवति इति वदन्ति। तात्पर्यज्ञानेन वाक्यार्थज्ञानं भवति इति वदन्ति। ते तात्पर्येण अर्थस्य पदार्थस्य स्मरणं भवति इति न वदन्ति। स्मरणं भवति इति ते न वदन्ति। अतः प्राचीनग्रन्थानां नवीनग्रन्थानां च विरोधः नास्ति। तर्हि जयन्तभट्टैः तात्पर्यशक्तिश्च इति कथम् उक्तम् इति चेत्, ततः पूर्वम् एकं विषयम् अहम् अत्र उपस्थापयामि। गंगायां घोषः इति वाक्यं प्रयुक्तम्। गंगायां घोषः इति वाक्यं प्रयुक्तम्। तत्र गंगापदेन गंगातीरं बोध्यते। अत्र तु कस्यापि विप्रतिपत्तिः नास्ति। गंगापदेन गंगातीरं कथं बोध्यते? लक्षणया बोध्यते। लक्षणया बोध्यते। अत्र प्रश्नः क्रियते, गंगापदेन गंगातीरं बोध्यते किल, का प्रक्रिया? अयं तु गंगायां घोषः इत्येव श्रुतवान्। मया ह्यः कश्चन विषयः वक्तव्यः आसीत्, इदानीम् उच्यते। गंगायां घोषः इति प्रयुज्यते, तत्र गंगापदस्य तीरम् अर्थः इति उच्यते। अस्माभिस्तु तथा प्रयोगः कर्तुं न शक्यते। अप्रयुक्तलक्षणा इति भविष्यति दोषः। तत्र काव्येषु महाकविप्रयोगेषु तत्र तत्र लाक्षणिकपदप्रयोगः वर्तते इति कृत्वा अस्माभिः तथा प्रयोक्तुं न शक्यते। भवान् मूर्खः इति अहं वदामि। मां मूर्खं वदति वा भवान् इति पृष्टे न मया मूर्खशब्देन लक्षणया विद्वान् विवक्षितः इति वक्तुं तु न शक्यते। अप्रयुक्तलक्षण दोषः काश्चिन् नैवा प्रयोगतः इति वार्तिकमस्ति। अप्रयुक्तलक्षणदोषः भवति। अस्तु, लक्षणस्थलम् अस्ति किल, तत्र पश्यन्तु। मया कः प्रश्नः कृतः? तात्पर्यं वृत्तिः भवति वा न वा? न भवति इति नैयायिकमतम् उपपाद्यते। इदं सर्वेषामपि मतं भवितुम् अर्हति। जयन्तभट्टेन कुतः उक्तम् इति प्रश्नः कृतः, तस्य समाधानं मया उच्यते। तत्र गंगायां घोषः इति प्रयुक्तम्। अहं शृणोमि गंगाशब्दस्य प्रवाहविशेषः अर्थः। सप्तमी विभक्तिः अस्ति, सप्तमी विभक्तेः अधिकरणत्वम् अर्थः, आधारत्वम् अर्थः। प्रवाहे घोषः वर्तते इति अहम् अवगच्छामि। अनन्तरम् अहं चिन्तयामि, प्रवाहे कथं घोषः भवितुम् अर्हति? घोष आभीरवल्ली स्यात्। घोषः वासस्थानं कथं प्रवाहे स्यात् इति अनन्तरम् अन्वय अनुपपत्ति प्रतिसन्धानं करोमि। ओ, तर्हि
गंगापदस्य गंगातीरम् अर्थः, शक्य संबंधः गंगा सामीप्यम् इति लक्षणां पुरस्कृत्य गंगातीरम् इति अर्थः मया स्वीक्रियते। इयं रीतिः। एतादृश रीतिः सर्वत्र न भवति। यष्टिः प्रवेशय मास्तु, काकेभ्यो दधि रक्ष्यताम् इति उच्यते। काकेभ्यो दधि रक्ष्यताम् इत्युक्तौ येन येन दध्नः उपघातः भवति तस्मात् सर्वस्मादपि दधि रक्षणीयमेव। तत्र काकाः नागताः, कश्चन बिडालः आगतः, शुनकः आगतः, तस्मात् दधि न रक्षणीयं वा? रक्षणीयमेव। तर्हि काकशब्दस्य दध्युपघातके लक्षणं क्रियते। तत्र अन्वयानुपत्तिर्नास्ति। काकेभ्यो दधि रक्ष्यताम्, तत्र का अनुपत्तिरस्ति? काकेभ्यः दध्नः रक्षणं तु कर्तव्यमेव, तत्र का अनुपत्ति? परन्तु तात्पर्य अनुपत्तिरस्ति। तात्पर्यं किम् अस्ति? सर्वतः दधि रक्षा तात्पर्य विषयः, सर्वतः दधि रक्षा तात्पर्य विषयः। इदानीं पश्यामः, तात्पर्य अनुपपत्या लक्षणा स्वीक्रियते। तत्र प्रश्नः भवति। गंगायां तत्र काकेभ्यो दधि रक्ष्यताम् इति प्रयुक्तं। काकेभ्यः दधि रक्षणं कर्तव्यम् इति ज्ञातं। काकपदस्य काकः अर्थः इति अनेन गृहीतं, वाच्यार्थः गृहीतः। अनन्तरं वक्तुः तात्पर्यं काक तद्भिन्नाः दधि उपघातकाः सर्वेपि काकपदेन ग्राह्याः इत्येव तात्पर्यं, बोधनीयाः इत्येव तात्पर्यम्। ये तात्पर्यं जानाति तस्य तात्पर्यस्य अनुपपत्तिर्भवति। यदि काकमात्रम् अर्थः इत्युच्यते, काकमात्रम् अर्थः इति यदि उच्यते तस्य तात्पर्यस्य अनुपपत्तिः, सत्यं वा अनुपपत्तिर्भवति। अभी किं कर्तव्यम् इति चेत् तात्पर्यम् अनुपपन्नं स्यात् इति कृत्वा काकपदस्य दध्युपघातकं सर्वम् अर्थः इति वक्तव्यम्। अत्र प्रश्नः भवति। पश्यन्तु, शक्यसम्बन्धः लक्षणः। एतादृश लक्षणाज्ञानात् पूर्वं तात्पर्यज्ञानमस्ति। भवता किम् उक्तं? तात्पर्यज्ञानं तु शाब्दबोधात् पूर्वम् अपेक्षितं, पदार्थस्मरणात् पूर्वं नापेक्षितम्। एवञ्च तात्पर्यं न वृत्तिः इति भवता उक्तम्। अत्र तु तात्पर्यज्ञानस्य पूर्वम् अपेक्षा अस्ति, अतएव तात्पर्यस्य अनुपत्ति प्रतिसन्धानं कृत्वा लक्षणां जानाति, लक्षणाज्ञानेन लाक्षणिकार्थं बुध्यते, जानाति, शाब्दबोधः भवति। एवञ्च तात्पर्यं वृत्तिः इति कुतः नोच्यते इति प्रश्नः। तत्र तत्त्वचिन्तामणिकारेण उक्तमस्ति, तात्पर्याधीना हि वृत्तिः न वृत्त्यधीनं तात्पर्यम् इति। अयम् आशयः। वृत्तिः तात्पर्य अनुसारेण भवति। तात्पर्यज्ञानं पूर्वं नियमेन कारणम् इति नास्ति। तात्पर्य अनुसारेण वृत्तिः प्रवर्तते। तात्पर्यज्ञानं नियमेन पूर्वम् अपेक्षितमिति नास्ति। अतः तात्पर्यज्ञानस्य शाब्दबोधकारणत्वमेव इति वदन्ति।
इदानीं पश्यन्तु जयन्तभट्टेन तात्पर्यशक्तिः इति किमर्थम् उक्तम् इति चेत् मुख्यशक्तिः अभिधाशक्तिः। अभिधाशक्ति भिन्नेषु स्थलेषु नाम गौणीवृत्तिः वा भवतु, लाक्षणिकी वृत्तिर्वा भवतु, व्यञ्जना वा भवतु, सर्वत्रापि तात्पर्य अनुरोधेनैव वृत्तिः प्रवर्तते इति कृत्वा सर्वासां वृत्तीनां सह तात्पर्यशक्तिः इति शब्देन उक्तवान्। एवञ्च तात्पर्यं तावत् पृथक् वृत्तिः नास्ति। तात्पर्य ज्ञानं कथं शाब्दबोधं प्रति कारणम् इति विषये अनन्तरमहं वदामि। अस्मिन् दिने अस्माभिः व्यञ्जनावृत्तिविषये, गौणीवृत्तिविषये, तात्पर्यवृत्तिः अस्ति वा न वा इति विषये च संक्षेपेण चिन्तितम्। अहम् उपसंहरामि अनेन वाग्व्यापारेण अस्मिन् दिने। आचार्यः नमस्कारः। नमस्कारः। मधुसूदन अडिग इति। मधुसूदन अडिग जानामि, भवन्तं पृच्छन्तु। नमस्कारः। मम प्रश्नः तत्र व्यञ्जनावसरे अर्थशक्तिमूलव्यञ्जनायां तत्र अनुमानं प्रयोक्तुं शक्यते इति नैयायिकानाम् अभिप्रायः खलु। एवं तत्र एषा मद्गमनानन्तरं प्राणत्यागं करोति विलक्षणशब्दप्रयोगात् इति उच्यमाने, तत्र शब्दप्रयोगे वैलक्षण्यं कथं जानीमः? तत्र इदमेव अस्ति। नैयायिकाः यत्र उपपादनं कर्तुं न शक्नुवन्ति तत्र विलक्षणे शब्दं प्रयुञ्जते। विलक्षणशब्दं तत्तु बहिः अस्माभिः उपादयितुं न शक्यते किल। इक्तु क्षीरगुडादीनां माधुर्यस्य अन्तरं तदा ख्यातुं सरस्वत्यापि शक्यते। एवं किल। इक्षुरसस्य माधुर्यं गुडस्य माधुर्यञ्च कथं भिन्नम् इति भवान् वक्तुं शक्नोति वा? न शक्नोति। मधुरम् इत्येव अनुभवेनैव वेद्यं तावदेव। तत्र विलक्षणशब्दप्रयोगः ज्ञायते किल। तत्र पुनः वृत्त्यन्तरं वा अनुमानान्तरं वा आश्रयते वा? अनुमानं तु आश्रयते किल। का नोपत्ति। अनुमानं तु बहुवारम् आश्रयितुं शक्यते, चिन्ता नास्ति। अनुमाने कोऽपि दोषः नास्ति, गौरवं न भवति। धन्यवादः। महेश भट्टः किमपि वक्तुम् इच्छति? महेश, भवान् किमपि पृच्छति वा? महेश पृच्छति। किं अन्म्यूट् करोतु शीघ्रम्। अन्म्यूट् कृत्वा पृच्छतु। एते पृच्छन्ति, वसन्तकुमार भट्टः, ते पृच्छन्तु। नाहं किमपि प्रष्टुकामोऽस्मि। मम मनसि महान् आनन्दः जायते भवतां सरला श्रुत्वा। धन्यवादः महोदय। महेश किं पृच्छति? महेशवर्यस्य म्यूट् अस्ति। सौरभ दुबे महोदयः किमपि? सौरभ अधुना श्रूयते। आम्, हरि ओम्। अहं प्रष्टुं शक्नोमि वा? आम्। आचार्यवर्येभ्यः रीतसर्वशास्त्रेभ्यः मम नमांसि अर्प्यन्ते। अयं सौरभ दुबे वर्तते आचार्य। मम एकः प्रश्नः अस्ति यत् आचार्य कुमारिल भट्टीय सिद्धान्ते अभिहितान्वयवादे वाक्यार्थ ज्ञानं तस्य हेतुः तात्पर्याख्या वृत्तिः तत्र स्वीक्रियते। तात्पर्याख्यां वृत्तिं विना अभिहितान्वयवादस्य कल्पना अथवा आधारः कथं संभावितुं शक्यते? तत्र तमेव आशयम् आचार्य मम्मटः अपि ब्रवीति। आम्, सत्यं।
मया इदं तु मध्ये स्पष्टम् उक्तं तत्र वृत्तिशब्दः यद्यपि प्रयुक्तः वाक्यार्थज्ञान उपयोगितया वृत्तिशब्दः तत्र अभिधान्वयवादिभिः प्राचीनैः प्रयुक्तः। अत एव खण्डदेवाचार्यः नवीनः स तु अत्यन्तं जागरूकतया तत्र वृत्तिशब्दं न प्रयुक्तवान्। वृत्तिश्चेत् पदार्थस्मरणे व्यापृता भवेत्। अत्र वृत्तिशब्द प्रयोगमात्रेण पदार्थ अभिधानानुकूला वृत्तिः इति नार्थः। अस्तु आचार्य आचार्य अलङ्कारिकैः अपि तात्पर्याख्या वृत्तिः स्वीक्रियते। तत्र अभिनवगुप्तपादाचार्यः अपि सत्यं लक्षणानन्तरं तात्पर्याख्यां वृत्तिं अवश्यं प्रतिपादयति। तत्र ते तु तात्पर्याख्यां वृत्तिं स्वीकुर्वन्ति। मया तत्र अन्ये प्रतापरुद्रीयेपि अस्ति तात्पर्याख्या वृत्तिः अस्ति इति सर्वं मया संगृह्य मम्मटवाक्यम् उदाहृतं मया तात्पर्यार्थोऽपि केषुचित् इति। आचार्य आचार्य एवं स्वीकर्तुं शक्नुमः वा यत् परम्परा सम्बन्धः लक्षणस्थले नैयायिकैः स्वीक्रियते यथा द्विरेफादि उदाहरणे। तत्र द्विरेफादि उदाहरणे परम्परा सम्बन्धः तात्पर्यविषये लक्षण इति कथ्यते। तथा नास्ति तथा सति शाब्दबोधः पदजन्य स्यात्। शाब्दबोधस्तु वाक्यजन्य। यदि परंपरा संबंध स्वीक्रियते तर्हि शाब्दबोधस्य पदजन्यत्वं स्यात्, वाक्यार्थस्य पदार्थत्वं स्यात्। अस्तु, अन्यः पृच्छतु। अन्यः कोऽपि नास्ति चेत् अहमस्मि सूर्यनारायणः इति। मम एकः भवन्तः उक्तवन्तः श्वः जहदजः लक्षणविषये वदामि इति। प्रायः एवं मया उक्तं वा? मया तथा श्वः उक्तवन्तः जगदजगलक्षणविषये उच्यते इत्युक्तम्। अहं विस्मृतवान्। तत्र मया यद् वाग्दानं क्रियते तत् मया पूरणीयमिति मम निर्बन्धः कोऽपि नास्ति। वदामि जगदजगलक्षणः इत्युक्तौ गङ्गायां घोषः इत्यत्रैव उदाहरणम् अस्ति। गङ्गाशब्दस्य स्वार्थः भवति। स्वार्थः यदि न त्यज्यते तर्हि अजः लक्षणः। गङ्गातीरम् इति अर्थः उच्यते चेत् स्वार्थः गङ्गापि वर्तते, अन्यः अर्थः तीरमपि वर्तते, अजः लक्षणः। यदि सर्वथा स्वार्थः त्यज्यते तीरम् इति बोध्यते चेत् तदानीं तु जहल् लक्षणः। जगत् स्वार्था लक्षणः, अजगत् स्वार्था लक्षणः इति पूर्णं पदम्। जहल् लक्षणः अजहल् लक्षणः इति व्यवहारमात्रं। जगत् स्वार्था लक्षणः। मम द्वितीयः प्रश्नः, सर्वैः दार्शनिकैः एतद् अङ्गीक्रियते वा? किम् अङ्गीक्रियते वा? जहल् लक्षणं। तत्र भोः मया उक्तं किल, प्राचीनवैयाकरणैः लक्षणैव नाङ्गीक्रियते। जगत् स्वार्था लक्षणः अजगत् स्वार्था लक्षणः सर्वैरपि अङ्गीक्रियते, परन्तु अजगत् स्वार्थाः सर्वाः वृत्तयः इति एकं वाक्यमस्ति। अजगत् स्वार्थः सर्वाः वृत्तयः इति स्वार्थत्यागः सर्वात्मना कर्तुं न शक्यते इत्यपि दर्शनसिद्धान्तः वर्तते। मया तु नैयायिकमते उक्तमस्ति। धन्यवादः। आचार्यं नमांसि। अधुना मीमांसकमते यत्र कृदन्तस्थले भावनायाः शाब्दत्वं नास्ति इत्युक्तं, अपि भावना कृदन्तस्थलेपि धातुप्रतिपाद्या। सत्यं। तत्र न्यायसुधा वाक्यस्य अर्थः तत्र धातुसम्बन्धे प्रत्ययाः इति वर्तते। तत्र इदानीं पश्यन्तु, ल्यप् अस्ति, क्त्वा अस्ति, ल्यप् अस्ति। एतादृशस्थले भावना प्रतीयते वा न वा? प्रतीयते। भावना प्रतीयते। एतस्यैव रेवतीषु वारवन्तीयम् अग्निष्टोम साम कृत्वा
पशुकामो ह्येतेन यजेत प्रतीयते। तत्र कृदन्तस्थले पाचकः लापकः इत्यादौ यथा आख्यातस्य भावना अर्थः तथा अर्थः तत्र नास्ति। प्राधान्येन नास्ति। भावनाश्रयः अर्थः, भावनाश्रयः अर्थः। तत्र तत्र वाच्यत्वं भावनायाः तत्र नास्ति। भावनाश्रयः वाच्यः। तत्र यदि एकदेशतया वाच्यत्वम् अस्ति इति न चिन्तनीयम्। सामान्यतः वाच्यत्वं तु भावनाश्रयस्य उच्यते, परन्तु अत्र प्रश्नः कः कृतः वर्तते सुधायां, तत्र भावना मुख्यविशेषिकबोधः कथं वक्तुं शक्यते? भावनायाः तत्र प्राधान्येन बोधः नास्ति किल इति पृष्टम्। तत्र वदति विशेषणतया तात्पर्यं तु तत्र वर्तते इति। तत्र भावनाश्रयः कृत्प्रत्ययार्थः, परन्तु तात्पर्यविषयत्वं भावनायामेव इति अर्थः। एकम् अन्यद् उदाहरणं वदामि वा, समयः कदाचित् भवति। अत्र यत्रोभे भावप्रधाने भवतः इति निरुक्तव्याख्यानम् अस्ति। तत्र उभे भावप्रधाने भवतः वाक्यैः आख्यातं प्रधानं तदर्थत्वाद् गुणभूतं नाम इति अस्ति। तत्र नैयायिकानां व्याख्यानं किं भवति? गुणभूतं नाम इत्युक्तत्वात् प्रथमान्तार्थः गुणभूतः किल इति चेते वदन्ति, इदं तु तात्पर्येण उक्तमस्ति। रामः ग्रामं गच्छति इति अस्ति। तत्र तु आङ्ग्लभाषायां स्ट्रेस् इति उच्यते। स्ट्रेस् कुत्र भवति? गमने स्ट्रेस् भवति। रामः वा कृष्णो वा इत्यत्र स्ट्रेस् नास्ति, गच्छति इत्यत्र स्ट्रेस् भवति। तदेव अत्र तात्पर्यवृत्त्या शाब्दत्वम् इति उक्तमस्ति। भावनायाः तात्पर्यवृत्त्या शाब्दत्वम् इति शब्दस्य अयमेव अर्थः। तत्र पूर्वापर न्यायसुधा ग्रन्थः मया न दृष्टः। एवम् एकः ग्रन्थः मया दृष्टः, मया उक्तः वर्तते। न्यायसुधा तु सागरः, केनापि न पठितः वर्तते। आचार्य सूर्य हेब्बारः अत्र बेंगळूरुतः आलङ्कारिकमते अनेकार्थस्य शब्दस्य स्थले सर्वत्रापि व्यञ्जना तु नाङ्गीक्रियते खलु? एवं सर्वत्र व्यञ्जनानि नास्ति। आम्, तदेव अर्थद्वय बोधः, तदनन्तरं संयोगादिभिः एकस्य अर्थस्य नियमनं, ततः परमपि यदि द्वितीय अर्थस्य तत्र प्रकरणादिकं तात्पर्यग्राहकम् इति उच्यते किल? आमां, संयोगादिभिः। तत्तु नैयायिकैरपि सहचरण इति एकं सूत्रमस्ति। तत्र बहुभिः तत्र अर्थनिर्णयः कर्तुं शक्यते इति उक्तमस्ति। तत् लक्षणाविषये उक्तमस्ति। अत्र तु तात्पर्यग्राहकाणि 16 उक्तानि वर्तन्ते वैयाकरणैः किल? आमां, संयोग विप्रयोगश्च साहचर्यं विरोधि तद् संयोगो विप्रयोगश्च। अस्तु, अन्यत् किमपि समापयामः वा? श्वः कः विषयः इति पश्यामः। भवन्तः पृच्छन्ति, मम बहु आनन्दः वर्तते, परन्तु बहुकालं तत्र मया तत्र उपपादनं कर्तुं न शक्यते प्रश्नानां समाधानरूपेण। अस्तु, धन्यवादः आचार्य। परन्तु भवन्तः पुनः पृच्छन्तु। नमस्कारः।